नियतिकृतनियमरहितां ह्लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमादधती भारती कवेर्जयति। अप्रस्तुतप्रशंसायाः पञ्चमः यः प्रकारः वर्तते तुल्ये प्रस्तुते सति तुल्याभिधानरूपः यः पञ्चमः प्रकारः। अत्र किं भवति, प्रस्तुतः यः पदार्थः तस्य तुल्यः तेन तुल्यः अप्रस्तुतः पदार्थः यत्र वर्ण्यते तत्र पंचमे प्रकारे त्रयः प्रकाराः भवन्ति। यतो हि हेतवः त्रयः भवन्ति, श्लेषः, समासोक्तिः, सादृश्यमात्रं च। क्वचन श्लेषवशात् अप्रस्तुतेन वाच्येन प्रस्तुतस्य प्रतीतिः भवति। क्वचन समासोक्तिवशात् अप्रस्तुतेन प्रस्तुतस्य प्रतीतिः भवति। क्वचन च सादृश्यमात्रेण अप्रस्तुतेन प्रस्तुतस्य प्रतीतिः भवति। तत्र श्लेषवशात् या श्लेष हेतुका अप्रस्तुत प्रशंसा भवति तस्य उदाहरणं पुंस्त्वादपि प्रविचलेत् इति पद्यम् उदाहृतम्। एतत् पद्य विषये पूर्वं विचारः जातः। तत्र पद्ये उक्तं वर्तते यत् पुरुषोत्तमः यः वर्तते भगवान् विष्णुः कृष्णः, स भगवान् विष्णुः एकं नियमं प्रतिपादितवान् यत् विश्वस्य उद्धारः कर्तव्यः, विश्वस्य कल्याणं कर्तव्यं। यद्यपि विश्वोद्धरण कर्मणि स्त्रीत्वम् आश्रयणीयं, स्त्रीवत आचरणीयम्, अथवा अधोगतिः भवेत्, अथवा याचनम् अपि भवेत्, याचन कारणात् लाघवम् अपि आगच्छेत्, तदापि विश्वस्य उद्धारः कर्तव्यः। यथा विष्णुना कृतं। मोहिन्यवतारं विधाय स्वस्मिन् स्त्रीत्वं स्थापितं, पुंस्त्वम् अपसारितं। पुंस्त्वस्य तत्र अभावः सूचितः। पुंस्त्वस्य प्रविचलनम् अस्ति। एवं विश्वोद्धाराय पाताले गमनं कृतम्, अधोदेशे गमनं कृतम्।
विश्वोद्धाराय बलेः याचनमपि विष्णुना कृतम्। विष्णोः एतैः त्रिभिः आचरणैः अयं नियमः सिद्धः भवति यत् विश्वस्य उद्धारः येन केनापि हेतुना कर्तव्यः तत्र न विचारणीयम् यत् मयि स्त्रीत्वं स्यात् अधोगतिः स्यात् अथवा याचन बलेन नीचत्वम् आगच्छेत्। अत्र पुरुषोत्तम शब्दस्य अर्थः रूढ़िशक्त्या बोधितः अर्थः विष्णुः। अत्र विष्णुरूपः अर्थः प्रकृतः नास्ति, अपितु प्रस्तुतः अर्थः कश्चन राजा वर्तते यस्य राज्यं सपत्नेन हृतं शत्रुणा हृतं तस्य प्रजाः शत्रुहस्तं गताः सन्ति पीड्यन्ते ताः प्रजाः। अतः प्रजानाम् उद्धाराय कश्चन तस्य राज्ञः समक्षं विष्णोश्चरित्रं वर्णयति। अनेन तस्य राज्ञः प्रतीतिः भवति कि भवतापि तथैव कर्तव्यम्। अत्र लज्जा न कार्या। यदि स्त्रीवेषं विधाय शत्रुः वञ्चनीयः तर्हि वञ्चनीयः। विश्वोद्धाराय छात्रोचितं कर्म यदि त्यक्तव्यं भिक्षाटनादि स्वीकर्तव्यं तदपि करणीयम्। एवं यः प्रबलः वर्तते ततः याचना अपि कर्तव्या। एवं पुरुषोत्तम शब्दस्य रूढ्या अर्थः बोध्यः अप्रस्तुतः वर्तते विष्णुः, किन्तु योगशक्त्या पुरुषोत्तम शब्दः अत्र राजानम् अपि प्रतिपादयति। अतः अर्थश्लेषः अत्र वर्तते यत्र एकः अर्थः वाच्यः भवति अपरश्च योगशक्त्या बोध्यः लक्ष्यः भवति। व्यङ्ग्यो वा भवति। अत्र योगशक्त्या व्यङ्ग्यार्थः वर्तते राजरूपः अर्थः, यतो हि लक्षणायाः अत्र अवसरः न वर्तते मुख्यार्थबाधाभावात्। एवं रसगंगाधरादौ प्रतिपादितं वर्तते यत्र मुख्यार्थबाधः न वर्तते तत्र योगशक्त्या अन्यः अर्थः न बोधयितुं शक्यते। योगशक्त्या केवलः अन्यः अर्थः न बोधयितुं शक्यते, यतो हि रूढ्या योगशक्तिः तत्र बाधिता भवति। अतः यभिधायाः प्रवृत्तिः न भवति अन्यार्थबोधने। लक्षणापि न भवति, यतो हि मुख्यार्थबाधः यत्र नास्ति। अतः व्यङ्ग्यः तत्र भवति। यथा उदाहरितं वर्तते अबलानां श्रियं हत्वा वारिवाहै सहानिशं
क्रीडन्ति च पलाः यत्र स कालः समुपागतः तत्र अबला शब्दः योगरूढ्यासक्त्या स्त्रियं बोधयति तत्र व्यञ्जनया पुनः दुर्बल पुरुषस्य बोधकः भवति ताबलानां दुर्बलानाम् इत्यर्थः। तथैव अत्रापि पुरुषोत्तम शब्देन राजरूपः यः अर्थः वर्तते स व्यञ्जनया बुद्ध्यः। एवं पुरुषोत्तम शब्दे अर्थश्लेषवशात् इह अप्रस्तुत प्रशंसा वर्तते। अत्र राजा वर्तते प्रस्तुतः स एव प्रतीयते। राजनी प्रस्तुते सति तत्तुल्यः अत्र विष्णुः वर्णितः। पुनः समासोक्तिवशात् भवति अप्रस्तुत प्रशंसा। तस्य उदाहरणं दीयते। येनास्यभ्युदितेन चन्द्रगमितः क्लान्तिं रवौ तत्र ते युज्येत प्रतिकर्तुमेव न पुनस्तस्यैव पादग्रहः क्षीणे नैतदनुष्ठितं यदि ततः किं लज्जसे नो मनाक् अस्त्वेवं जडधामता तु भवतः यद्व्योम्नि विस्फुर्जसे। अत्र प्रसंगः वर्तते। कश्चन पुरुषः अस्ति, स पूर्वं धनिकः आसीत्, किन्तु पश्चात् तस्य धनं नष्टं, स क्षीणधनः सञ्जातः। स क्षीणधनः पुरुषः स्वशत्रोः एव आश्रयं गृह्णाति। यः शत्रुः निरन्तरं तं पीडितवान् तमेव शत्रुं स सेवते। ततः किमपि धनं लभते सगर्वं भ्रमति च गर्वं करोति च। तो एतादृशं क्षीणधनं पुरुषं प्रति केनचित् रवेः चन्द्रस्य च व्यवहारः वर्ण्यते। अत्र प्रस्तुतः क्षीणधनः कश्चन पुरुषः और तस्य आश्रयभूतः कश्चन शत्रुः, यः दुष्टः निरन्तरं पीडितवान् स वर्तते। अप्रस्तुतः यत्र उच्यते चन्द्रः रविश्च। चन्द्रेण अत्र क्षीणधनस्य प्रतीतिः भवति पुरुषस्य, रविना च संतापकस्य शत्रोः प्रतीतिः भवति। अत्र उच्यते अप्रस्तुतः रविचन्द्रवृत्तान्तः। अत्र कथयति कविः कि हे चंद्र, येन अभ्युदितेन त्वं क्लान्तिं गमितः। यदा सूर्यस्य उदयः भवति तर्हि चन्द्रस्य प्रभा तिरस्कृता भवति, क्लान्ता भवति। तो उदयमात्रेण यः सूर्यः तव कान्तिं हृतवान्, त्वं येन रविणा
क्लेशितः। तो हे चंद्र, अभ्युदितेन उदितमात्रेण येन रविना त्वं क्लान्तिं गमितः खेदं प्रापितः प्रभापहारकत्वेन प्रभायाः कान्तेः हरणेन त्वं क्लान्तिं गमितः खेदं प्रापितः तत्र रवौ तस्मादेव रवेः त्वं पादग्रहं करोसि। तो तत्र रवौ प्रतिकर्तुमेव युज्येत। यह अपकारी रविः वर्तते तं रविं प्रति त्वया अपकारः एव कर्तव्यः आसीत्, रवेः विरोधः एव कर्तव्यः आसीत्, उचितः आसीत्। तत्र रवौ प्रतिकर्तुम् एव युज्येत ते तव कृते। किन्तु त्वं किं करोसि? अमावास्यायां तेनैव रविना स्थित्वा तस्य पादग्रहणं करोसि। पादशब्देन अत्र रविपक्षे चंद्रपक्षे किरणग्रहं करोति। तत्र श्रूयते यत् अमावास्यायां तिथौ चंद्रः सूर्येन सह संगच्छते। अमा सहैव सूर्याचंद्रमसौ यत्र तिष्ठतः सा तिथिः अमावास्या उच्यते। अमावस्यादन्यतरश्चाम् इति निपातितं वर्तते। तो अमावस्यापि भवति अमावास्या अपि भवति, उभौ शब्दौ भवतः। तो अमावास्यायां चंद्रः सूर्यस्यैव करं किरणं गृहीत्वा पादं गृहीत्वा क्रमशः शुक्लपक्षे प्रकाशते इति प्रसिद्धिः वर्तते। तर्हि अत्र कविः कथयति येन रविना त्वम् अभ्युदयमात्रेण क्लेशितः तस्य रवेः पादग्रहः न समीचीनः। अत्र किरणरूपः अर्थः पादशब्दस्य वर्तते, एवं च चरणग्रहणरूपः अर्थः अपि अस्ति यस्य। तो पादग्रहः यत्र पादशब्दे वर्तते श्लेषः। अत्र चंद्रे कस्यचन तादृशस्य क्षीणधनस्य व्यवहारः प्रतीयते। यद्यपि यत्र पादशब्दे श्लेषः अस्ति, किन्तु अत्र चंद्रे व्यंजनया प्रतीयते कस्यचित् तादृशस्य पुरुषस्य व्यवहारः यः अपकर्तुः एव पादं गृह्णाति। एवं अपकर्तृ व्यवहारः रवौ प्रतीयते। यद्यपि पादशब्दे श्लेषः अस्ति, किन्तु विशेष्यभूतः यः चंद्रशब्दः रविशब्दश्च तत्र अनेकार्थकता नास्ति। समासोक्त्यलंकार प्रकरणे एतत् प्रतिपादितं वर्तते यत् श्लिष्ट विशेषण सामर्थ्यात् यत्र
अप्रकृतस्य व्यवहारः प्रतीयते तत्र समासोक्तिः भवति। अत्र पादग्रह इति सामर्थ्यात् इति पादग्रह इति विशेषण सामर्थ्यात् तत्र रवौ चंद्रे तादृशस्य असहायस्य क्षीणधनस्य व्यवहारः प्रतीयते। रवौ तु संतापकस्य कस्यचन व्यवहारः प्रतीयते। तो उच्यते तो युज्येत प्रतिकर्तुमेव न पुनः तस्य एव पादग्रहः उचितः। यदि त्वं हे चंद्र यदि त्वं कथयसि एतत् मया क्षीणेन अनुष्ठितम्, अहं क्षीणः जातः कलातः रहितः जातः, अतएव एतत् कार्यं कृतं यत् शत्रोः चरणग्रहणं मया कृतं। तर्हि क्षीणत्वेन यदि शत्रोः चरणं गृहीतं तर्हि शत्रोः चरणं गृहीत्वा शत्रुणा एव उपकृतः सन् त्वम् आकाशे सगर्वं कथं प्रकाशसे कि अहमपि प्रकाशवान् पूर्णः चंद्रः अस्मि। तर्हि मनागपि ईषदपि तव लज्जा न भवति कि येन अपकृतः तस्यैव चरणग्रहणं कृत्वा ततः किमपि लब्ध्वा आत्मानं महान्तं ख्यापयसि। विशेष रूपेण त्वं विस्फुर्जसे। तो क्षीणेन एतदनुष्ठितं यदि एवं उच्यते ततः मनागपि त्वं किं न लज्जसे लज्जां करोसि। यद् व्योम्नि विस्फुर्जसे, व्योम्नि विशेष रूपेण त्वं प्रकाशसे सगर्वं प्रकाशसे। एतेन प्रतीयते कि भवतः जड़धामता वर्तते। डलयोः वर्णयोः अभेदः स्वीक्रियते, अतः जड़ इत्यस्य अर्थः जलधामता भवति चंद्रपक्षे। किंतु अन्य पुरुष पक्षे जड़धामता जड़स्य जाड्यस्य आश्रयता त्वयि वर्तते। त्वयि जाड्यं वर्तते, मूर्खता वर्तते। धाम शब्दः धामन शब्दः वर्तते, असौ शब्दः चंद्र पक्षे तेजः वाचकः प्रकाश वाचकः वर्तते। आरोपितः यः कश्चन तादृशः पुरुषः भवति तत्र धाम शब्दस्य गृहम् आश्रयः अर्थः। तर्हि जाड्यस्य धामता त्वयि वर्तते। तस्मादेव कारणात् शत्रोः एव किमपि लब्ध्वा शत्रोः एव पादग्रहणं कृत्वा ततः त्वं सगर्वं व्योम्नि उदेशि इति अर्थः वर्तते। अत्र चंद्रे तादृशस्य क्षीणधनस्य शत्रुतः किमपि लब्ध्वा गर्वं कुर्वाणस्य पुरुषस्य व्यवहारः प्रतीयते। रवौ तु तत्शत्रोः व्यवहारः अत्र प्रतीयते। एवं चंद्रे रवौ च तादृश पुरुषद्वय व्यवहारस्य प्रतीत्या समासोक्तिः अस्ति। किंतु अत्र प्रकृतः वर्तते
कश्चन अन्यः क्षीणधनः राजा स चंद्रवर्णनेन रविवर्णनेन च व्यंजनया अत्र प्रतिपाद्यते। अत्र पुनः शंका जायते, अत्र समासोक्तिः एव अलंकारः कथं न स्वीक्रियते। यदि समासोक्तिः स्वीक्रियते चंद्रे रवौ च अन्यस्य पुरुषस्य व्यवहारः गम्यः यदि व्यंग्यः यदि मन्यते तर्हि समासोक्तिः एव भवतु। तर्हि तत्र उक्तं वर्तते टीकाकारैः कि समासोक्तौ किं भवति। समासोक्तौ प्रस्तुतस्य वर्णनं भवति। प्रस्तुतः अर्थः तत्र वाच्यः भवति। अप्रस्तुतः अर्थः तत्र व्यंग्यः भवति। यथा संध्यावर्णनस्य प्रसंगः वर्तते तर्हि केनचित् उच्यते अयमैन्द्री मुखं पश्य रक्तं चुंबति चंद्रमाः। तो अत्र चंद्रमाः वर्तते प्रस्तुतः, तस्मिन् नायक व्यवहारस्य प्रतीति भवति। आरोपित नायक व्यापारः चंद्रः, प्रस्तुतः आरोपित नायिका व्यापारा आरोपित नायिका व्यापारा ऐन्द्री दिक् तत्र प्रतीयते। एवं समासोक्तौ अप्रस्तुत व्यवहारस्य आरोपः भवति, प्रस्तुतस्य वाच्यता भवति। किंतु अत्र यह प्रसंगः वर्तते, अयम् श्लोकः यं राजानं प्रति कथ्यते स राजा कश्चन वर्तते प्रस्तुतः। चंद्रः रविश्च प्रस्तुतो न अस्तः। अत्र अप्रस्तुतः यः चंद्रः तत्र कस्यचिन तादृशस्य क्षीणधनस्य शत्रुसेवकस्य शत्रुलब्धधनस्य सगर्वम् आत्मानं प्रदर्शयतः पुरुषस्य प्रतीतिः भवति। एवं अत्र अप्रस्तुते चंद्रे तत्पुरुष व्यवहार प्रतीतिः, एवं अप्रस्तुते रवौ अत्र तादृश संतापक शत्रु व्यवहार प्रतीतिः अस्ति। अतः यत्र समासोक्तिः वक्तुं न शक्यते, वस्तुतः समासोक्तेः छाया यत्र वर्तते। समासोक्तिः अलंकारः नास्ति। चंद्रस्य वर्ण्यमानस्य चंद्रस्य रवेश्च अत्र अप्रस्तुतत्वात्। अतः समासोक्ति हेतु का अत्र अप्रस्तुत प्रशंसा एव अत्र अस्ति। आरोपित तादृश क्षीणधन नायक व्यवहारस्य चंद्रस्य एवं तादृश क्षीणधन संतापक शत्रु व्यवहारस्य रवेः अत्र वर्णनं वर्तते। यौ रविचंद्रौ अत्र अप्रस्तुतौ अस्तः। अतः समासोक्ति हेतु का अत्र अप्रस्तुत प्रशंसा अस्ति। तुल्यता उभयत्र वर्तते। आरोपित तादृश क्षीणधन व्यवहारे चंद्रेपि पादग्रहणादि रूपः पादग्रहणादि धर्मः वर्तते। एवं प्रकृतः यः राजा वर्तते
सोपि राजा किं करोति क्षीणधन संजातः अतः स्वशत्रोः एव सेवकः संवृत्तः शत्रोः एव चरणचुम्बनं कृत्वा ततः किमपि धनं लब्ध्वा पुनः आत्मानं सगर्वं प्रदर्शयति। अतः अत्र अप्रस्तुत प्रशंसा एव वर्तते, समासोक्तेः छाया वर्तते, आभासः वर्तते वस्तुतः। एवं समासोक्त्यापि अप्रस्तुत प्रशंसा पंचमी या अस्ति सा भवति। तर्हि एतत् उदाहृतं येनास्यभ्युदितेन चन्द्रगमितः इत्यादि पद्यम्। पुनः अग्रे वर्तते यत्र समासोक्तेः छाया समासोक्तेः आभासः न भवति, केवलं सादृश्यं भवति। तो सादृश्य मात्रेण यत्र वर्ण्यमानेन वाच्येन अप्रस्तुतेन प्रस्तुतस्य प्रतीतिः भवति। तत्र उच्यते आदाय वारि परितः सरितां मुखेभ्यः किं तावदर्जितमनेन दुरर्णवेन क्षारीकृतं च बड़वा दहने हुतं च पातालकुक्षिकुहरे विनिवेशितं च। अत्र कश्चन तादृशः पुरुषः राजादिरूपः अथवा अन्यः तादृशः धनाढ्यः वर्णितः वर्तते, यः अन्येभ्यः जनेभ्यः धनम् आहृतवान्, धनम् अर्जितवान्, पुनश्च तद्धनस्य अपव्ययं करोति। एवं पराहृतधनः अपव्ययकारी अत्र कश्चन पुरुषः प्रस्तुतः वर्तते। तं पुरुषम् उद्दिश्य अत्र वक्त्रा उच्यते यत् अनेन दुरर्णवेन, दुरर्णवः, अर्णवः नाम समुद्रः, तद्दूषितः यः अयं वर्तते समुद्रः, तेन समुद्रेण तावत् किम् अर्जितं, किं यशः अर्जितम् अनेन दूषितेन समुद्रेण, तेन किं कृतं, याः सरितः भवन्ति नद्यः ताः मधुरजलाः सन्ति। तर्हि सरितां मुखेभ्यः सर्वाः सरितः सर्वाः नद्यः तस्मिन्नेव दूषिते समुद्रे पतन्ति। समुद्रः सरितां मुखेभ्यः परितः वारि आदाय वारि गृह्णाति, और जलं गृहीत्वा किं करोति, मधुरम अपि जलं स क्षारी करोति, लवणयुक्तं करोति, यत् अपेयं भवति। एवं पेयं जलम् अपेयं करोति। पुनः किं करोति, बड़वाग्निः तत्र भवते, तब बड़वाग्नौ स हवनं करोति, अर्थात बड़वाग्निना मधुरं जलं स दग्ध्वा वाष्परूपेण विनाशयति। किंचित जलं यद्भवति तत् पातालस्य कुक्षिकुहरे पातालोदर छिद्रे प्रवेशयति इति वर्णितं वर्तते। तो अनेन दुरर्णवेन, अनेन दूषितेन समुद्रेण सरितां नदीनां मुखेभ्यः
परितः सर्वतः वारियादाय जलं गृहीत्वा किम अर्जितम, किमपि न अर्जितम, न यशः अर्जितम, अयशः एव अर्जितम वस्तुतः। किम कृतम अनेन तच्छारीकृतम लवणीकृतम बड़वा दहने वड़वाग्नौ हुतम तत्र दग्धम। और पाताल कुक्षि कुहरे पातालस्य या कुक्षि वर्तते उदरम तत्कुक्षि रूपे कुहरे छिद्रे विशेष रूपेण निवेशितं स्थापितं च। एवं अत्र समुद्रस्य वर्णनं कृतं वर्तते। अनेन प्रस्तुतः स पुरुषः प्रतीयते यः सम्यक् धनानि न्यायोपार्जितानि यानि धनानि आसन् तानि धनानि अन्येभ्यः स सञ्चितवान् गृहीतवान् पुनश्च अपव्ययं कृतवान् द्यूतादौ वेश्यादौ च नाशितवान्। और किंचित धनम तत्र स्थाने स्थापितवान् यद् द्रष्टुं न शक्यते क्वचन विदेशादौ तथा स्थापितवान् यत् कश्चित् न जानीयात्। एवं पाताल कुक्षि कुहरे कि यत्र कश्चिदपि न जानीयात् तब पाताल देशे अपि धनम जह रक्षति। तो अनेन न्यायोपार्जित धनेभ्यः पुरुषेभ्यः धनम धनानि गृहीत्वा स अपव्ययं कृतवान् पुनश्च तादृशे स्थाने असौ स्थापितवान् सञ्चितवान् यत् स्थानं या यत्रत्यं धनं कथंचिदपि ज्ञातुं न शक्यते। तर्हि अप्रस्तुतः यः वर्तते यत्र समुद्रः तस्मिन् समुद्रेऽपि अपव्ययकारित्वम् अनुचितकारित्वं वर्तते। एवंच प्रकृते वर्ण्यमाने पुरुषेऽपि अनुचितकारित्वं वर्तते सादृश्यं वर्तते। अतः सादृश्यवशात् अत्र अप्रस्तुत प्रशंसा विद्यते। एवं सादृश्य मात्रेण अत्र न श्लेषः नास्ति यतोहि सर्वे शब्दाः अत्र अभिधया एकमेव अर्थं बोधयन्ति। एवं दुरर्णवे अत्र समुद्रे श्लिष्ट समुद्रः यः वर्तते विशेष्यवाचकः शब्दः तस्य विशेषणम् अपि तथा श्लिष्टं नास्ति। तर्हि अत्र सादृश्य मात्रेण अप्रस्तुत प्रशंसा वर्तते। एवं अप्रस्तुत प्रशंसायाः पंच प्रकाराः भवन्ति। पंचमः प्रकारः यः वर्तते स त्रिविधः भवति। श्लेष हेतुकः समासोक्ति हेतुकः अर्थात समासोक्ति छाया हेतुकः एवं च सादृश्य मात्र हेतुकः। अत्र सर्वत्र अप्रस्तुत प्रशंसायाम् अप्रस्तुतः अर्थः वाच्यः भवति। प्रस्तुतः एव अर्थः तत्र गम्यः प्रतीयमानः भवति। समासोक्तौ तु प्रस्तुतः एव अर्थः वाच्यः भवति अप्रस्तुतः अर्थः तत्र गम्यः प्रतीयमानः वा भवति। एवं समासोक्तेः अप्रस्तुत प्रशंसायाः अयं भेदः वर्तते। अयं यः वर्तते पंचमः प्रकारः तस्य प्रकारान्तरेणापि त्रैविध्यं भवति। क्वचन तादृशम् अप्रस्तुतं वर्तते यत्र वाक्यार्थः
स्वयमेव उपपन्नः भवति, बाधितः न भवति। अतः तत्र यदि प्रतीयमानस्य प्रस्तुतस्य आरोपः यदि न क्रियते तदापि वाक्यार्थस्य संगतिः भवति, असंगतिः न भवति। तो क्वचित प्रतीयमानस्य अर्थस्य अध्यारोपं विनापि एषा पंचम प्रकारा या प्रस्तुत प्रशंसा वर्तते सा भवति। क्वचन एवं भवति यत् प्रतीयमानस्य अर्थस्य आरोपः कर्तव्यः एव, अन्यथा वाक्यार्थः यः वर्ण्यमानः भवति स वाक्यार्थः सर्वथा असंगतः भवति इति द्वितीयः भवति तत्र प्रकारः। तृतीयः भवति कि तादृशं वाक्यं भवति यत्र कस्मिंश्चित् अंशे प्रतीयमानस्य आरोपः आवश्यकः, कस्मिंश्चित् अंशे तु प्रतीयमानस्य आरोपः आवश्यकः न भवति। एवं त्रिविधः भवति। तत्र उच्यते प्रथमम् इयं च। त इयं च अर्थात इयं या वर्तते पंचमी अप्रस्तुत प्रशंसा, सा काचित वाच्ये प्रतीयमानार्थानध्यारोपेणैव भवति। प्रतीयमानस्य अर्थस्य यः अनध्यारोपः, आरोपः यः न अस्ति तो अनध्यारोपेण आरोपस्य अभावेनैव भवति। यथा उदाहरणम् अत्र दीयते। तत्र प्रस्तुतः अर्थः अस्ति कि कश्चित् दुष्प्रभुः वर्तते, दूषितः दुष्टः राजा वर्तते, अतीव धनाढ्यः वर्तते, स सर्वान् पीडयति। तर्हि सर्वैः विचारितं कि स दुष्टः अस्ति, समर्थः अस्ति, तर्हि किं कर्तव्यं, तस्य सर्वं धनं राज्यं हर्तव्यम्। तर्हि विचारः क्रियते नहीं, यदि यस्य रिक्तता भविष्यति तदा पुनः अधिकं क्लेशयिष्यति असौ। अतः स पूर्णः एव तिष्ठतु। एतादृशः प्रसंगः अत्र वर्तते। तर्हि अत्र समुद्रः तत्र अप्रस्तुत रूपेण वर्ण्यते कि अब्धेरंभः स्थगित भुवना भोगपाताल कुक्षेः पोतोपाया यहि बहवः लंघनेपि क्षमन्ते आहो रिक्तः कथमपि भवेत् एष दैवात् तदानीं को नाम स्यात् अवटकुहरा लोकनेप्यस्य कल्पः। अत्र उच्यते यत् पोतोपाया, पोतः जलतरण साधनं वर्तते, नौकादि वर्तते, यानपात्रं वर्तते। तो पोतः वर्तते, तरण साधनं वर्तते, पोतः वर्तते उपायः, साधनं येषां ते पोतोपायाः ये भवन्ति वणिजः, व्यापारं ये कुर्वन्ति, वाणिज्यं ये कुर्वन्ति, ये समुद्रे वाणिज्यं कुर्वन्ति ते सांयात्रिकाः उच्यन्ते। तो सांयात्रिकाः पोतवणिजः, पोतवणिक इति नाम वर्तते। समुद्र मार्गेण ये वाणिज्यं कुर्वन्ति ते सांयात्रिकाः भवन्ति, पोतवणिजः भवन्ति। तो पोतोपायाः ये सन्ति, सांयात्रिकाः ये सन्ति, ते बहवः अपि अब्धेः अम्भः लंघने क्षमन्ते। पोतरूपम् उपायं गृहीत्वा
जलतरण साधनं गृहीत्वा ते समुद्रस्य जलं तरतुं समर्थाः भवन्ति। तो बहवः पोतोपायाः इह अस्मिन् जगति लंघनेपि क्षमन्ते, अब्धेः लंघनेपि क्षमन्ते, अब्धेः समुद्रस्य लंघने ते सक्षमाः भवन्ति। कीदृशस्य अब्धेः कीदृशस्य समुद्रस्य, अब्धि शब्दः समुद्रवाचकः, कीदृशस्य समुद्रस्य, तो अंभस्थगित भुवना भोग पाताल कुक्षेः। यह समुद्रः अंभोभिः जलैः भुवनस्य विस्तारः पातालस्य कुक्षिश्च व्याप्तवान्, येन समुद्रेण स्वजलद्वारा सकलं भुवनं व्याप्तं वर्तते, सकलं भूगोलं व्याप्तं वर्तते, परिवृतं वर्तते। एवं पातालेपि यस्य जलस्य व्याप्तिः वर्तते, तो अंभोभिः जलैः स्थगितः आच्छादितः भुवनस्य आभोगः विस्तारः पातालस्य कुक्षिश्च पातालस्य उदरं च येन तस्य अब्धेः। तो अंभस्थगित भुवना भोग पाताल कुक्षेः लंघनेपि एते पोतोपायाः बहवः वणिजः समर्था भवन्ति। किन्तु यदि अयं समुद्रः रिक्तः भवेत्, जलेन हीनः भवेत्, तदा तु तत्र एतादृशः महान् महतोपि महान् गर्तः भवेत्, यस्य गर्तस्य दर्शनेपि कश्चन क्षमः न स्यात्। विशालस्य तादृशः विशालः गर्तः केन द्रष्टुं शक्यते। अतः जलपूर्णता एव अस्य समुद्रस्य समीचीनायस्ति, न तु जलहीनता। आहो रिक्तः अथवा कथमपि भवेत् एष दैवात्, एष समुद्रः यदि दैवात् कथमपि रिक्तः भवेत्, तदानीं कः नाम पुरुषः कल्पः भवेत्। कुत्र, तो अवटकुहरालोकने। अवटः गर्तः यः वर्तते, तो गर्त रूपं यत् कुहरं वर्तते, तस्य अवलोकनेपि तर लंघनं तु दूरे तिष्ठतु, तस्य दर्शनेपि कः कल्पः भवेत्, कः समर्थः भवेत् इति यत्र वर्णितं वर्तते। अत्र कथितं समुद्रस्य पूर्णता या वर्तते सा सम्यक् अस्ति, रिक्तता या वर्तते सा समीचीना नास्ति। यतोहि तस्य समुद्रस्य लंघनम् अपि नौकादिभिः शक्यं कर्तुं शक्यं, किन्तु तस्य अतीव भीषणः गर्तः द्रष्टुं न शक्यः। एवं समुद्रस्य यत्र वर्णनं वर्तते, अत्र वाच्यार्थः अनुपपन्नः नास्ति। वाक्यार्थः यत्र संगतः एव वर्तते। एवं अब्धेः वर्णनेन अत्र सप्रस्तुतः राजा प्रतीयते, दुष्टः राजा, यः धनेन परिपूर्णः वर्तते। अतः तस्य धनपूर्णता यदि अस्ति, तर्हि यथा कथञ्चित् नयं विनयं च आश्रित्य अयं सेवितुं शक्यते, ततः लाभः कर्तुं शक्यते। किन्तु यदि यस्य रिक्तता भविष्यति, तदा अतीव क्रुद्धः सन् सर्वानपि धक्ष्यति,
अतः अस्य पूर्णता एव अत्र भवतु। अस्मिन् पूर्णे सति ततः सेवादिना किमपि लब्धुं शक्यते। एवं अप्रस्तुतस्य समुद्रस्य वर्णनेन समुद्रतुल्यः कश्चन तादृशः दुष्प्रभुः व्यज्यते। तो तादृशस्य दुष्प्रभोः अत्र यदि आरोपः न क्रियते अत्र, तदापि वाक्यार्थः अत्र उपपन्नः अस्ति। समुद्रः एतादृशः भवत्येव। यदि जलम् अस्ति तर्हि तस्य तरणं कर्तुं शक्यते। यदि रिक्तः भवेत् तर्हि तो अतीव हाहाकारः भवेत्, अतीव हानि भवेत्। तस्य अवटस्य दर्शनेपि कश्चिदपि समर्थः न भवेत्, सर्वे म्रियेरन्। तो एवं अत्र प्रतीयमानार्थस्य अनध्यारोपणेनैव आरोपस्य अभावेनैव अत्र वाच्यः सिद्धः वर्तते। अतः पंचम प्रकारा एषा वर्तते यत्र अप्रस्तुत प्रशंसा। किंतु क्वचित् प्रतीयमानस्य यावत् अध्यारोपः न क्रियते तर्हि तत्र वाक्यार्थः एव असंगतः भवति। तो क्वचित् अध्यारोपेनैव इति उच्यते। अत्र प्रस्तुतः वर्तते कश्चन धनिकः वर्तते, किंतु केनचित् कारणेन जात्यादिना वा स अत्र केनचित् कारणेन अधमः वर्तते। तस्मात् धनिकात् कश्चिदपि धनं न स्वीकर्तुम् इच्छति। स धनं दातुं यत् प्रयत्नः भवति, धनं यातुं स इच्छति। अहं कस्यचित् उपकारं कुर्याम्, मम पार्श्वे बहूनि धनानि सन्ति, किन्तु कश्चिदपि तस्य पार्श्वे धनग्रहणाय न गच्छति। तेन उपकृतः भवितुं कश्चिदपि नेच्छति इति प्रकृतः तादृशः पुरुषः वर्तते। अतः तस्मिन् प्रसंगे अत्र वृक्षस्य वर्णनं वर्तते, शाखोटक नामकस्य वृक्षस्य। तो कस्त्वं भोः कथयामि देवहतकं मां विद्धि शाखोटकं वैराग्यादिव वक्षि साधु विदितं कस्मादिदं कथ्यते वामे नात्र वटस्तमभगजनः सर्वात्मना सेवते न छायापि परोपकार करणे मार्गस्थितस्यास्ति मे। अत्र कश्चित् पथिकः शाखोटक वृक्षस्य समीपे गच्छति। शाखोटक वृक्षः स उच्यते यः श्मशानस्य समीपे अस्ति। तो श्मशाने शवस्य दाहः भवति तर्हि चिताज्वालाभिः यस्य पत्राणि दग्धानि सन्ति एवं शाखाः अपि तथा अल्पदग्धानि सन्ति, तादृशः वृक्षः यत्र शाखोटक शब्देन उक्तः। इदं पद्यं ध्वन्यालोके लभ्यते। तत्र अभिनवगुप्तेन लोचने लिख्यते श्मशानाग्निज्वालावलीढ लता पल्लवादिः तद्वृक्षाश्रिताः याः लताः सन्ति ताः अपि श्मशानाग्निना आलीढाः सन्ति, शोषिताः सन्ति, दग्धाः सन्ति। तो एतादृशः तादृशैः शाखा लता पत्रैः युक्तः वृक्षः शाखोटकः वर्तते। तस्य पार्श्वे कश्चित् पथिकः गच्छति, तर्हि शाखोटकः वृक्षः तं पान्थं पृच्छति कि कस्त्वं भोः। पान्थः यः वर्तते स पान्थः एव वृक्षं प्रति
प्रश्नं करोति कि त्वं कः असि भोः, तो कस्त्वं भोः? तदा शाखोटक वृक्षः वदति कथयामि, अहं वदामि, अहं भाग्यहीनः अस्मि, तो दैवहतकं दैवेन भाग्येन हतं मां त्वं शाखोटकं विद्धि, अहं शाखोटक नामकः एतादृशः वृक्षः अथवा भूतावासः यत्र प्रेतः निवसति भूतावासद्रुमः अस्मि, अयमपि शाखोटक शब्दस्य अर्थः कृतः वर्तते। तर्हि पथिकः पृच्छति वैराग्यादिव वक्षि, तुम वैराग्यात् कथं वदसि? तर्हि स वदति सम्यक् त्वया विदितम्, अहं वैराग्यादेव ब्रवीमि। पुनः पान्थेन उच्यते इदं कस्मात् उच्यते, वैराग्यात् कथम् उच्यते भवता? तर्हि स कथयति मम वाम भागे एकः बटवृक्षः वर्तते, वामे नात्र बटः, तत्र सर्वे अध्वगजनः, सर्वः अध्वगजनः, अध्वगानां पान्थानां पथिकानां समूहः तत्र गच्छति और तं बटं सर्वात्मना सेवते अध्वगजनः, अर्थात् तस्य छायायां विश्रामं कुर्वन्ति, तत्र शाखापत्रादिकम् अपि गृह्णन्ति, तं बटवृक्षं अन्येऽपि पूजयन्ति च, किन्तु मम छायापि या वर्तते तस्याः आश्रयणं कश्चिदपि न करोति, तो मम छायापि परोपकार करणे समर्था नास्ति, अतः मम जन्म व्यर्थं वर्तते, नो छायापि परोपकार करणे, यद्यपि अहं मार्गस्थितः अस्मि, मार्गे एव पथिकाः येन मार्गेण गच्छन्ति तन्मार्गे एव अहं स्थितः, अहं समीपे अस्मि, तथापि ते मम छायामपि न सेवन्ते, और बटस्य तु छायामपि सेवन्ते, बटं पूजयन्ति अपि विश्राम्यन्ति, अतः अहं वैराग्यात् वच्मि, मम जन्म व्यर्थं वर्तते। अत्र वाच्यार्थः यः वर्तते, अप्रस्तुतः यः शाखोटक वृक्षस्य अत्र वर्णनं वर्तते, अप्रस्तुतम् अस्ति वर्णनं, तत् बाधितं वर्तते। वाक्यार्थः बाधितः, यतो हि वृक्षः एवं न केनचित् पान्थेन सह वार्तालापं कर्तुं समर्थः जडत्वात्, पान्थः अपि क्वचन न दृश्यते लोके, यः तादृशं वृक्षं एवं प्रश्नं कुर्यात्। तर्हि अत्र सम्पूर्णः यः वाक्यार्थः स अनुपपन्नः वर्तते, अतः यत्र शाखोटक शब्देन शाखोटक रूपे वृक्षे तादृशस्य निर्विन्नस्य धनिकस्य व्यवहारः प्रतीयते, यस्य धनं किंचिदपि कश्चित् अन्यः ग्रहीतुं न शक्नोति, तद्धनं हि अपवित्रम् अन्यैः मन्यते, अरे अस्य धनम् अपवित्रं वर्तते, तो तस्य व्यवहारः अत्र प्रतीयते। तो कस्त्वं भोः इत्यादौ प्रतीयमानस्य अध्यारोपः एव कृतः वर्तते। तो क्वचित् प्रतीयमानस्य अध्यारोपेणैव भवति एषा अप्रस्तुत प्रशंसा, किंतु क्वचन अंशतः प्रतीयमानस्य अप्रस्तुतस्य आरोपः अपेक्षितः भवति, अंशतः न भवति। तर्हि तस्य श्लोकः वर्तते, सोपूर्वो रशना विपर्यय विधिः तत्कर्णयोः चापलं दृष्टिः सा मद विस्मृतस्वपरदिक् किं भूयसोक्तेन वा अंतः शून्यकरो निषेव्यते इति भ्रातः क्व एष ग्रहः। अत्र या अप्रस्तुत प्रशंसा वर्तते, तत्र अप्रस्तुतस्य
प्रतिपादकम यत वाक्यम वर्तते तस्मिन् वाक्ये पदरूपाः केचन अंशाः प्रतीयमानस्य आरोपम नित्यत्वेनैव अपेक्षन्ते केचन ये सन्ति ते तु विकल्पेन आरोपः कर्तुं शक्यते तदापि वाक्यार्थः संगच्छते न क्रियते तदापि संगच्छते। तर्हि अत्र एकः प्रसंगः वर्तते कालस्तु जातः वर्तते किन्तु अयं प्रसंगः समाप्तिमेति तु झटिति समापयामि। अत्र अस्ति यत् प्रस्तुतः अत्र वर्तते कश्चन तादृशः दुष्टः दुर्जनः पुरुषः यह दुर्जनः पुरुषः पूर्वापर विरुद्धं वदति किमपि कथयति पूर्वं पुनः अन्यत् किमपि वदति स जिह्वां परिवर्तयति मिथ्या वदति या पूर्वापर विरुद्धं वदति एवं पैशून्यं करोति पिशुनतां करोति कर्णयोः किमपि जपति कर्णे जपः अयं सूचकः वर्तते। एवं च स दुष्टः गर्वेण उन्नतः भवति गर्वेण स न जानाति कः मम स्वकीयः वर्तते कः वर्तते परकीयः त स्वकीयः अपि तेन अवमन्यते परकीयः अपि तेन अवमन्यते। तादृशं दुर्जनं पुरुषं कश्चित् सज्जनः यः वर्तते स सेवते धनादि लाभाय तं तादृशं दुर्जनं सेवमानं सज्जनं प्रति कश्चित् भ्रमर व्याजेन कथयति तो स अत्र वर्णितं तद्वर्णितं वर्तते कि हे भ्रमर हे भृंग त्वया अयं यः वर्तते वारणः गजः स गजः किमर्थं निसेव्यते अयं गजः त्वया न सेवनीयः कथं सुपूर्वो रसना विपर्यय विधिः। अत्र आख्यानं भवति यत् गजानां जिह्वा विपरीता भवति। यदा तारकासुरः जातः तदा देवाः तद्धननार्थं ब्रह्माणम् उपतस्थुः उपगताः। ब्रह्मणा उक्तं यत् अग्नेः सकाशात् शिववीर्य संभवः यदा कार्तिकेयः भविष्यति तदा तारकासुरः हनिष्यते। तदा देवाः अग्निम् अन्वेष्टुम् आरब्धवन्तः। अग्निः यः वर्तते स भीतः सन् तत्र अश्वत्थ वृक्षे प्रच्छन्नः। तर्हि अन्विष्यन्तः देवाः मध्ये मार्गं गजम् अपश्यन् ते पृष्टवन्तः अत्र त्वया अग्निः क्वापि प्रच्छन्नः दृष्टः। तर्हि गजेन अभ्यधायि गजेन उक्तं यत् अश्वत्थ वृक्षे अग्निः प्रच्छन्नः। एतत् श्रुत्वा अग्निः क्रुद्धः जातः। ततः गजः अग्निना शप्तः यत् इतः प्रभृति गजानां जिह्वा विपरीता भविष्यति। अतः गजः ततः प्रभृति स्पष्टं वक्तुं न प्राभवत् इति आख्यानं वर्तते। तदेव अत्र अस्ति कि सः अपूर्वः गजस्य रसनायाः जिह्वायाः विपर्ययस्य विधि वर्तते। एवं कर्णयोः चापलं भवति चपलौ कर्णो भवतः। तो हे भ्रमर यदि गमिष्यसि तत्पार्श्वे तदा कर्णतालेन हतः सन् त्वं मरिष्यसि। तो
सरस अपूर्वः स रसना विपर्य विधि वर्तते कर्णयोः तच्चापलम वर्तते। और गजः अपि मदः स्यन्दते तस्मात् मदजलम निस्यन्दते। अतः गजः अपि स्वं परम न जानाति। तो मदेन विस्मृता स्वस्य परस्य च दिक् येन यया सा वर्तते गजस्य दृष्टिः। गजस्य दृष्टिः अपि मदेन आच्छादिता वर्तते। किं भूयसा उक्तेन अधिकम उक्तेन किं कि हे भ्रमर सर्वं विस्मृतवान् असि। भ्रमर, हे भ्रमर त्वं सर्वं विस्मृतवान्। यत अयं वारणः जः वर्तते स गजः अद्य जः अन्तः शून्यकरः। गजस्य करः शुण्डादण्डः ज भवति स मध्ये शून्यः भवति। तो यत् अन्तः शून्यकरः जः गजः स निषेव्यते। तो हे भ्रातः एष कः ग्रहः वर्तते तव कः दुराग्रहः वर्तते प्राणान् स्वकीयान् हन्तुं कथम एतादृशः गजः सेव्यते। अयम वाक्यार्थः तु अस्ति भ्रमर वृत्तान्तः गज वृत्तान्तः यः वर्तते स सोत्र अप्रस्तुतः अस्ति। तर्हि अत्र उक्तं वर्तते कि भ्रमरेण गजः न सेवनीयः। यतः गजः न सेवनीयः। तत्र हेतुः किं वर्तते तत्कर्णयोः चपलता कि मद लोभात् यदि कर्ण समीपे स गच्छति तो कर्णतालेन हतः स मरिष्यति। तो कर्णयोः चापलम यत् वर्तते तत् वस्तुतः गजस्य भ्रमरेण असेवने हेतुः अस्ति। किंतु रसना विपर्य विधि यत् वर्तते अथवा तस्य शुण्डादण्डस्य यत् शून्यत्वं वर्तते तत् भ्रमरस्य असेवने हेतुः नास्ति। मदः यः वर्तते स तु प्रत्युत भ्रमरस्य सेवने हेतुः वर्तते। तो मदः अस्ति तो मदस्तु सेवने हेतुः अस्ति, असेवने हेतुः नास्ति। एवं भ्रमरस्य असेवने रसना विपर्यासः शून्यकरत्वं च हेतुः नास्ति। एवं कर्णयोश्चापलम् इत्यस्मिन् अंशे तु वाच्यार्थः यत्र संपन्नः भवति। गजस्य कर्णौ चपलौ अतः स गजः न सेवनीयः। अत्र प्रतीयमानस्य प्रस्तुतस्य आरोपः यदि न क्रियते तदापि वाक्यार्थः संगतः भवति। किंतु रसना विपर्य विधि मद विस्मृत स्वपरदृक् इत्यत्र प्रतीयमानार्थाध्यारोपेण एव वाक्यार्थः संगच्छते। यतो हि प्रतीयमानः अर्थः वर्तते तादृशः दुर्जनः जः रसनां स्वकीयां जिह्वां परिवर्तयति। सम्मुखे किमपि वदति पश्चात् किमपि वदति पूर्वं किमपि वदति पश्चात् किमपि वदति। तो रसना विपर्य प्रकारः यः वर्तते स प्रतीयमाने तादृशे प्रस्तुते दुर्जने एव संभवति। एवं मदेन गर्वेण स्वस्य परस्य च अदर्शनं यत् वर्तते तदपि तत्रैव संभवति। तो दुर्जनस्य असेवने हेतुः यत्र वर्तते मदेन स्वपरयोः विस्मरणं रसनायाः विपर्ययः और कर्णयोः चापलम कि स पैशून्यं करोति तो कर्णयोः चपलः स वर्तते। तो तस्य तादृशस्य दुर्जनस्य असेवने अत्र एतत् सर्वं हेतुः अस्ति। किंतु भ्रमणस्य असेवने केवलं कर्णयोश्चापलम् एव हेतुः वर्तते। अतः यत्र अंशतः प्रतीयमानस्य आरोपः तादृशपुरुषस्य दुष्टस्य आरोपः आवश्यकः वर्तते और अन्तः शून्यकरत्वम् अपि दुर्जनस्य असेवने हेतुः वर्तते। तस्य करः यः वर्तते स शून्यः भवति हस्तः
किमपि कृपणः वर्तते स किमपि दातुं न समर्थः। एवं अत्र अन्तः शून्यकरत्वं रसनाविपर्यय विधिः कर्णयोः चापलं मदेन स्वपरयोः अदृष्टिः एतत् सर्वं यत् वर्तते तत् प्रतीयमानस्य तादृश दुष्ट पुरुषस्यैव असेवने हेतुः अस्ति और भ्रमरस्य असेवने हेतुः नास्ति। मदस्तु प्रत्युत सेवने हेतु वर्तते कर्ण चापलम एव केवलम हेतु अस्ति भ्रमणस्य असेवने। तर्हि अत्र अंशतः अध्यारोपः आवश्यकः अंशतः प्रतीयमानस्य प्रस्तुतस्य अध्यारोपः न आवश्यकः। अतः भृंग शब्देन तादृशः पुरुषः यत्र अप्रस्तुतः एव प्रतीयते येन तादृशः दुष्टः पुरुषः सेव्यते। अस्तु अद्य कालः अधिकः जातः। अत्र लिखितम् अत्र रसना विपर्यासः शून्यकरत्वं च भ्रमरस्य असेवने न हेतुः कर्णचापलं तु हेतुः वर्तते मदः तु प्रत्युत सेवने निमित्तम् अस्ति। एवं काव्य प्रकाशे अप्रस्तुत प्रशंसा या वर्तते सा पंचधा विचारिता वर्तते। तत्र पंचमः यः प्रकारः वर्तते तत्र त्रयः प्रकाराः संभवन्ति कि प्रतीयमानस्य अध्यारोपः आवश्यकः, क्वचन तु न आवश्यकः, क्वचन अंशतः आवश्यकः, क्वचन अंशतः आवश्यकः। एतावदेव।